व्यापारं चतुराननैकविहृतौ व्याकुर्वती कुर्वती। रुद्राक्षग्रहणं करेण सततं वागूर्मिकल्लोलिता। उत्फुल्लं धवलारमिन्दमधरी कृत्य स्फुरन्ती सदा। श्रीकामाक्षि सरस्वती विजयते त्वन्मन्दहासप्रभा। कर्पूरद्युतितस्करेण महसा कल्माषयन्त्याननम्। श्रीकामाक्षि शिवप्रिये पतिरिव श्रीमन्दहासोऽपि ते। आलिङ्गत्यपि तीवरां स्तननटीं बिम्बाधरं चुम्बति। प्रौढं रागभरं व्यनक्ति मनसो धैर्यं धुनीतेतराम्। वैशद्येन च विश्वतापहरणक्रीडापटीयस्तया। पाण्डित्येन पचेलिमेन जगतां नेत्रोत्सवोत्पादने। कामाक्षि स्मितकन्दलैस्तव तुलाम् आरोढुमुद्योगिनि। ज्योत्स्नासौ जलराशिपोषणतया दूष्यां प्रपन्नादशाम्। लावण्याम्बुजिनी मृणालवलयैः शृङ्गारगर्जद्विप। ग्रामण्यश्रुतिचामरैः तरुणिमस्वाराज्यबीजाङ्कुरैः। आनन्दामृतसिन्धुवेचिपृषदैः आस्याब्जहंसैस्तव। श्रीकामाक्षिमथानमन्दहसितैः मत्कं मनः कल्मषम्। उत्तुङ्गस्तनमण्डली परिचलन्माणिक्यहारच्छटा। चञ्चच्चोणिमपुञ्जमध्यसरणिं मातः परिष्कुर्वती। या वैदग्ध्यमुपैति शङ्करजटा कान्तारवाटीपतत्। स्वर्वापीपयसस्मितद्युतिरसौ कामाक्षि ते मञ्जुला। सन्नामैकजुषा जनेन सुलभं संसूचयन्ती शनैः। उत्तुङ्गस्य विरादनुग्रहतरोरुत्पत्स्यमानं फलम्। प्राथम्येन विकस्मरा कुसुमवत् प्रागल्भ्यमभ्येयुषि। कामाक्षि स्मितचातुरी तव मम क्षेमङ्करी कल्पताम्। धानुष्काग्रसरस्य लोलकुटिलभ्रूलेखत्वया बिभ्रतः। लीलालोकशिलीमुखं नववयः साम्राज्यलक्ष्मीपुषः। जेतुं मन्मथमर्दिनं जननि ते कामाक्षि हासाङ्कुरः। वल्गुर्विभ्रमभूभृतो वितनुते सेनापतिप्रक्रियाम्। यन्नाकम्पत कालकूडकबलीकारे चुचुम्बेन यत्। ग्लान्या चक्षुषिरूषितानलशिखे रुद्रस्य तत्तादृशम्। चेतो यत्प्रसभं स्मरज्वरशिखि ज्वालेन लेलिह्यते। तत्कामाक्षि तव स्मितांशुकणिका हेलाभवं प्राभवम्। सम्भिन्नेव सुपर्वलोकतटिनी वीचीचयैर्यामुनैः। सम्मिश्रेव शशाङ्कदीप्तलहरी नीलैर्महानीरदैः। कामाक्षि स्फुरिता तव स्मितरुचिः कालाञ्जनस्पर्धिना। कालिम्ना कचरोचिषाम्यतिकरे काञ्चिद्दशामश्नुते। जानीमो जगदीश्वरप्रणयिनि त्वन्मन्दहासप्रभां। श्रीकामाक्षि सरोजिनीमभिनवामेषा यतः सर्वदा। आस्येन्दोरवलोकने पशुपतेः अभ्येति सम्फुल्लतां। तन्द्रालुस्तदभाव एव तनुते तद्वैपरीत्यक्रमम्। यान्ती लोहितिमानमभ्रतटिनी धातुच्छटाकर्दमैः। भान्ति बालगभस्तिमालिकिरणैः मेघावली शारदी। बिम्बोष्ठद्युतिपुञ्जचुम्बनकला शोणायमानेन ते। कामाक्षि स्मितरोचिषा समदशामारोढुमाकाङ्क्षते। श्रीकामाक्षी मुखेन्दुभूषणमिदं मन्दस्मितं तावकं नेत्रानन्दकरं तथा हिमकरो गच्छेद्यथा तिक्मतां। शीतं देवि तथा यथा हिमजलं सन्तापमुद्रास्पदं श्वेतं किञ्च तथा यथा मलिनतां धत्ते च मुक्तामणिः। त्वन्मन्दस्मितमञ्जरीं प्रसुमरां कामाक्षि चन्द्रातपं सन्तः सन्ततमामनयत्यमलता तल्लक्षणं लक्ष्यते। यन्नासौ विधुनोति तापमधिकं नाभ्यन्तरं मानस ध्वान्तं तत्खलु दुःखिनो वयममि केनेति जानीमहे। नम्रस्य प्रणयप्ररूढकलहश्छेदाय पादाब्जयोः मन्दं चन्द्रकिशोरशेखरमणेः कामाक्षि रागेण ते। बन्धूकप्रसवश्रियं जितवतो बह्मीयसीं तादृशीं बिम्बोष्ठस्य रुचिं निरस्य हसितज्योत्स्नावयस्यायते। मुक्तानां परिमोचनं विदधतः तत्प्रीतिनिष्पादिनी भूयो दूरत एव धूतमरुतस्तत्पालनं तन्वती। उद्भूतस्य जलान्तरादविरतं तद्दूरतां जग्मुषि कामाक्षि स्मितमञ्जरी तव कथं कम्बोस्तुलामश्नुते। श्रीकामाक्षि तव स्मितद्युतिझरी वैदग्ध्यलीलायितं पश्यन्तोऽपि निरन्तरं सुविमलं मान्या जगन्मण्डले। लोकं हासयितुं किमर्थमनिशं प्राकाश्यमातन्वते मन्दाक्षं विरहय्य वस्तुविभवो मन्दारचन्द्रादयः। क्षीराब्धेरपि शैलराजतनये त्वन्मन्दहासस्य च श्रीकामाक्षिवलक्षिमोदयनिधेः किञ्चिद्भिदां ब्रूमहे। एकस्मै पुरुषाय देवि सददौ लक्ष्मीं कदाचित् पुरा सर्वेभ्योऽपि ददात्यसौ तु सततं लक्ष्मीं च वागीश्वरीं। श्रीकाञ्चीपुररत्नदीपकलिके तान्येव विश्वान्तरे चाकोराणि चराचरेश्वरि परं धन्यानि मन्यामहे। कम्पातीरकुटुम्बचङ्क्रमकला चुञ्चुनिकामाक्षिते नित्यं यानि मृदुस्मितेन्दुमहसामास्वादमातन्वते। शैत्यप्रक्रममाश्रितोऽपि नमतां जाड्यप्रथां धूनयन् रागव्यञ्जनपेशलोऽपि गिरिजे वैमल्यमुल्लासयन्। लीलालापपुरःसरोऽपि सततं वाचं यमान् प्रीणयन् कामाक्षि स्मितरोचिषां तव समुल्लासः कथं वर्ण्यते। श्रोणीचञ्चलमेखलामुखरितं लीलागतं मन्थरं भ्रूवल्लीचलनं कटाक्षवलनं मन्दाक्षवीक्षाचनं यद्वैदग्ध्यमुखेन मन्मथरिपुं सम्मोहयन्त्यञ्जसा श्रीकामाक्षि तव स्मिताय सततं तस्मै नमस्कुर्महे। श्रीकामाक्षि मनोज्ञमन्दहसितज्योतिष्प्ररोहे तव स्फीतश्वेतिमसार्वभौमसरणिप्रागल्भ्यमभ्येयुषी। चन्द्रोऽयं युवराजतां कलयते चेटीधुरं चन्द्रिका गङ्गा सा च सुधाझरी सहचरी साधर्म्यमालम्बते। ज्योत्स्ना किं तनुते फलं तनुमताम् औष्ण्यप्रशान्तिं विना त्वन्मन्दस्मितरोचिषा तनुमतां कामाक्षिरोचिष्णुना। सन्तापोऽपि निवार्यते नववचः यः प्राचुर्यमङ्कूर्यते। सौन्दर्यं परिपूर्यते जगति सा कीर्तिश्च सञ्चार्यते। वैमल्यं कुमुदश्रियां हिमरुचः कान्त्यैव सन्धुक्ष्यते। ज्योत्स्नारोचिरपि प्रदोषसमयं प्राप्यैव सम्पद्यते। स्वच्छत्वं नवमौक्तिकस्य परमं संस्कारतो दृश्यते। कामाक्ष्याः स्मितदीधितेः विशदिमा नैसर्गिको भासते। प्राकाश्यं परमेश्वरप्रणयिनि त्वन्मन्दहासश्रियः श्रीकामाक्षि मम क्षिणोतु ममता वैचक्षणीमक्षयां। यद्भीत्येव निलीयते हिमकरो मेघोदरे शुक्तिका गर्भे मौक्तिकमण्डली च सरसी मध्ये मृणाली च सा। हेरम्बे च गुहे च हर्षभरितं वात्सल्यमङ्कूरयन् मारद्रोहिणि पूरुषे सह भुवं प्रेमाङ्कुरं व्यञ्जयन्। आनम्रेषु जनेषु पूर्णकरुणा वैदग्ध्यमुक्तालयन् कामाक्षि स्मितमञ्जिमा तव कथं कारं मया कथ्यते। सङ्क्रुद्धद्विजराजकोऽपि वरितं कुर्वन् द्विजैः सङ्गमं वाणी पद्धतिदूरकोऽपि सततं तत्साहचर्यं वहन्। अश्रान्तं पशुदुर्लभोऽपि कलयन् पत्यौ पशूनां रतिं श्रीकामाक्षि तव स्मितामृतरसस्यन्दोमयि स्यन्दताम्। श्रीकामाक्षि महेश्वरे निरुपमप्रेमाङ्कुरप्रक्रमम् नित्यं यः प्रकटीकरोति सहजामुन्निद्रयन्माधुरीं तत्तादृक्तव मन्दहासमहिमा मातः कथं मानितां तन्मूर्ध्नासुरनिमग्नां च कलिकामिन्दोश्च तां निन्दति। ये माधुर्यविहारमण्डपभुवो ये शैत्यमुद्राकरा ये वैशद्यदशा विशेषसुभगास्ते मन्दहासाङ्कुराः। कामाक्ष्याः सहजं गुणत्रयमिदं पर्यायतः कुर्वतां वाणीगुम्भनडम्बरे च हृदये कीर्तिप्ररोहे च मां। कामाक्ष्या मृदुलस्मितांशुनिकरा दाक्षान्तके वीक्षणे मन्दाक्षग्रहिलाहिमद्युतिमयूखाक्षेपदीक्षाङ्कुराः। दाक्ष्यं पक्ष्मलयन्तु माक्षिकगुड द्राक्षाभवं वाक्षु मे सूक्ष्मं मोक्षपथं निरीक्षितुमपि प्रक्षालयेयुर्मनः। जात्या शीतलशीतलानि मधुराण्येतानि पूतानि ते गाङ्गानीव पयांसि देवि पटलान्यल्पस्मितज्योतिषां। येनः पङ्कपरम्परामलिनितां एकाम्रनाथप्रिये श्रीकामाक्षि परं मदीयधिषणां प्रक्षालयन्तु क्षणात्। अश्रान्तं परतन्त्रितः पशुपतिस्त्वन्मन्दहासाङ्कुरैः श्रीकामाक्षि तदीयवर्णसमता सङ्गेन शङ्कामहे। इन्दुं नाकधुनीं च शेखरयते मालां च धत्तेन वैः वैकुण्ठैरवकुण्ठनं च कुरुते धूले च यैर्भास्मनैः। श्रीकामाक्षि भवप्रिये मृदुवचः सौरभ्यमुद्रास्पदं प्रौढप्रेमलतानवीनकुसुमं मन्दस्मितं तावकं मन्दं कन्दलति प्रियस्य वदना लोके समाभाषणे श्लक्ष्णे कुट्मलति प्ररूढपुलके चाश्लेषणे फुल्लति। किं त्रैस्रोतसमम्बिके परिणितं स्रोतश्चतुर्थं त्वमं पीयूषस्य समस्ततापहरणं किं वा द्वितीयं वपुः। किं स्विन्नैकटिकं गिरो मधुरिमाम् आभ्यासाय गव्यं पयः। कामाक्षि स्मरशासनप्रियतमे मन्दस्मितं तावकम्। भूषावक्त्रसरोरुहस्य सहजा वाचां सखी शाश्वती नीवी विभ्रमसन्ततेः पशुपतेः सौधीदृशां पारणा। जीवातुर्मदनश्रियः शशिरुचे उच्चाटनी देवता श्रीकामाक्षि गिरामभूमिमयते हासप्रभामञ्जरी। सूतिश्वेतिककन्दलाय वसतिः शृङ्गारसारश्रियः पूर्तिः सूक्तिझरीलसस्य लहरी कारुण्यपाथो निधेः। वाटी काचन कौसुमी मधुरिम स्वाराज्यलक्ष्म्यास्तव श्रीकामाक्षि ममास्तु मङ्गलकरी हासप्रभा चातुरी। उत्तुङ्गस्तनमण्डलस्य विलसन् लावण्यलीलानटी रङ्गस्य स्फुटमूर्ध्वसीमनिमुहुः प्राकाश्यमभ्येयुषी। श्रीकामाक्षि तव स्मितद्युतिदतिः बिम्बोष्ठकान्त्यङ्कुरैः चित्रां विद्रुममुद्रिकां वितनुते मौक्तीं वितानश्रियम्। जन्तूनां जनिदुःखमृत्युलहरी सन्तापनं कृन्ततः प्रौढानुग्रहपूर्णशीतलरुचो नित्योदयं बिभ्रतः। श्रीकामाक्षि विसृत्वरा इव करा हासाङ्कुरास्ते हठात् आलोकेन निहन्युरन्धतमसः तोमस्य मे सन्ततिम्। स्वाभाव्यात्तव वक्त्रमेव ललितं सन्तोषसम्पादनम् शम्भोः किं पुनरञ्चितस्मितरुचः पाण्डित्यपात्रीकृतम्। अम्भोजं स्वत एव सर्वजगतां चक्षुः प्रियं भावुकं कामाक्षि स्फुरिते शरद्विकसिते कीदृग्विधं भ्राजते। कुम्भिर्निर्मलमानसैर्विदधते मैत्रीरसं निर्मलं कर्तुं कर्मलयं च निर्मलतमां कीर्तिं लभन्तेतरां। सूक्तिं पक्ष्मलयन्ति निर्मलगुणां यत्तावकाः सेवकाः तत्कामाक्षि तव स्मितस्य कलया नैर्मल्यसीमानिधेः। आकर्षण्णयनानि नाकि सदसां शैत्येन संस्तम्भयन् इन्दुं किं च विमोहयन् पशुपतिं विश्वार्तिमुच्चाटयन्। हिंसन् स्मृतिडम्बरं तव शिवे हासाह्वयो मान्त्रिकः श्रीकामाक्षि मदार्तितापतमसो विद्वेषणे चेष्टताम्। क्षेपीयः क्षपयन्तु कल्मषभयानि अस्माकमल्पस्मित ज्योतिर्मण्डलचङ्क्रमास्तव शिवे कामाक्षिरोचिष्णवः। पीडाकर्मठकर्मघर्मसमय व्यापारतापानल श्रीपातानववर्षहर्षणसुधा स्रोतस्विनीशीकराः। श्रीकामाक्षि तव स्मितैन्दवमहः पूरे परिस्फूर्जति प्रौढां वारिधि चातुरीं कलयते भक्तात्मनां प्रातिभं। दौर्गत्यप्रसरास्तमः पटलिका साधर्म्यवामिभ्रते किं किं कैरवसाहचर्यपदवीरीत्यां न धत्ते पदम्। मन्दारादिषु मन्मथारिमहिषि प्राकाश्यरीतिं निजां कादाचित् कतया विशङ्क्य बहुशो वैशत्यमुद्रागुणः। श्रीकामाक्षि तदीयसङ्गमकलात् मन्दीभवत्कौतुकः सातत्येन तव स्मिते वितनुते स्वैरासनावासनाम्। इन्धाने भववीतिहोत्रनिवहे कर्मौघचण्डानिल प्रौढिं नाबहुलीकृते निपतितं सन्तापचिन्ताकुलं। मातर्मां परिषिञ्च किञ्चिदमलैः पीयूषवर्षैरिव श्रीकामाक्षि तव स्मितद्युतिकरणैः शैशिर्यलीलाकरैः। भाषाया रसनाग्रखेलनदुषः शृङ्गारमुद्रासखी लीलाजातरते सुखेन नियमस्नानाय मेनात्मजे। श्रीकामाक्षि सुधामयीव शिशिरा स्रोतस्विनीतावकी गाढानन्दतरङ्किता विजयते हासप्रभा चातुरी। सन्तापं विरलीकरोतु सकलं कामाक्षिमच्चेतना मज्जन्ती मधुरस्मितामरधुनी कल्लोलजालेषु ते। नैरन्तर्यमुपेत्य मन्मथमरुत् लोलेषु येषु स्फुटं प्रेमेन्दुः प्रतिबिम्बितो वितनुते कौतूहलं धूर्जटेः। चेतः क्षीरपयोधिमन्थनचलत् रागाख्यमन्थाचल क्षोभव्यावृतिसम्भवां जननि ते मन्दस्मितश्रीसुधां। स्वादं स्वादमुदीतकौतुकरसं नेत्रत्रयी शाङ्करी श्रीकामाक्षि निरन्तरं परिणमति आनन्दवीचीमयी। आलोके तव पञ्चसायकरिपोः उद्दामकौतूहल प्रेङ्खन्मारुतघट्टनप्रचलितादानन्ददुग्धाम्बुधेः। काचिद्वीचिरुदञ्चति प्रतिनवा संवित्प्ररोहात्मिका तां कामाक्षि कवीश्वरास्मितमिति व्याकुर्वते सर्वदा। सूक्तिशीलयते किमत्रितनये मन्दस्मितात्ते मुहुः माधुर्यागमसम्प्रदायमथवा सूक्तेस्तु मन्दस्मितम्। इत्थं कामपि गाहते मम मनः सन्देहमार्गभ्रमीं श्रीकामाक्षि न पारमार्थ्यसरणिस्फूर्तौ निधत्ते पदम्। क्रीडालोलकृपासरोरुहमुखी सौधाङ्गनेभ्यः कवि श्रेणीवाक्परिपाटिकामृतझरी सूतीगृहेभ्यः शिवे। निर्वाणाङ्कुरसार्वभौमपदवी सिंहासनेभ्यस्तव श्रीकामाक्षि मनोज्ञमन्दहसिते ज्योतिष्गणेभ्यो नमः। इमां पञ्चशतीं यस्तु नित्यं भक्तियुतः पठेत् श्रीकामाक्षी भवेत्तस्य प्रसन्ना च वरप्रदा।